నారాయణీయం దశకం 65 గోపీజనాయ కథితం నియమావసానే మారోత్సవం త్వమథర్సాదయితుం ప్రవృత్తః సాంద్రేణ చాంద్రమహసా శిశిరీకృతాసే ప్రాపూరయో మురళికాం యమునా వనాంతే सम्मोचनाभिरुदितस्वरमण्डलाभिः सम्मोचयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेह कृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपरा च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयिकान्ततनो समेताः काचिन्निजाङ्गपरिभूषणमादधाना वेणुप्रणादमुपकर्ण्य कृतार्धभूषाः त्वामागताननु तथैव विभूषिताभ्यः ता एव संरुचिरे तव लोचनाया हारं नितम्बभुवि काचन धारयन्ती काञ्चीञ्च कण्ठभुवि देव समागता त्वां हारित्वमात्मजगनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात् काचित् कुचे पुनरसज्जितकञ्चुलीका व्यामोहतः परवधूर्विरलक्ष्यमाणा त्वामाययो निरुपमप्रणयाति भारा राजाभिषेकविधये कलसीधरे वा काचित् गृहात् कलनिरेतु परमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्य देहं विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमाननुधन्यधन्याः जारात्मनानन परमात्मतया स्मरन्त्यो नार्यो गतः परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मिताद्रवदनकरुणावलोकी निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्यहर मे पवने सरोगान् नारायण अखिलगुरो भगवन्नमस्ते।